श्रीगणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवा सस्तनूभिः व्यशेमं देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्ताक्षो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। रतं वचमि सत्यं वचमि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्ध्वातात् अवाधरातात् सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मया, त्वम् आनन्दमयस्त्वं ब्रह्ममया, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूभर्वः स्वरो। गणादि पूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वारः परतराः अर्धेन्द्रुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यं रूपम्, अनुस्वारः शान्त्यरूपं, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धि। सैषा गणेशविद्या गणकऋषिः, नीचगायत्री छन्दः, गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रदं स वरदं स हस्तैर्बिभ्राणं, मूषकध्वजं रक्तं लम्बोदरं, शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं, रक्तपुष्पै सुपूजितं, भक्तानुकम्पिनं देवं, जगत्कारणम् अच्युतम्, आविर्भूतं च सृष्टयादो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये,
नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीर्षयोधिते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नेन बाध्यते, स सर्वतः सुखमेधते, स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाशयति, प्रातर्धियानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधियानोपविघ्नो भवति, धर्म अर्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं, यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामं धीते तं तं नेन साधयेत। अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति। चतुर्थामनश्रण जपति स विद्यावान् भवति। इत्यर्थवर्णवाक्यं ब्रह्मद्यावर्णं विद्यात् न बिभेति कदाचनेति। यो दुर्वांकुरे यर्जति स वैश्रवणोपमो भवति। यो लाजेर्यर्जति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साध्यसभीत्यर्जति स सर्वं लभते, स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्या प्रतिमासनिद्धो वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। ससर्विद्भवति, ससर्विद्भवति य एवं वेद इत्युपनिषत्। ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। इति श्री गणपति अथर्वशीर्ष समाप्तम्।